अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। अस्माकं छत्तीसगढ़ संस्कृत शिक्षा सेवा संस्थाने अधुना वयं समवेताः संस्कृत महोत्सवस्य अस्मिन् कार्यक्रमे चतुर्थदिवसे अस्मिन् दिवसे अत्र वयं शिक्षकाणां संस्कृत संभाषणम् इयं प्रतियोगिताम् अधिकृत्य अत्र आश्रित्य विराजमानाः वर्तन्ते। मम पुरस्तात् अत्र विराजमानाः आचार्याः प्रोफेसर महेशचंद्र शर्मा महोदयाः। अहम् एतेषाम् आचार्याणां प्रणतिपुरस्सरं स्वागतं व्याहृत्य अत्र नमो नमः। आमां प्रणमाञ्जलिं विनिवेदयामि। इतोपि मम पुरस्तात् अन्येपि आचार्याः अत्र विराजन्ते। अस्माकं तत्तत् कोणेभ्यः अर्थात् तत्तत् मण्डलेभ्यः ये संयोजकाः संयोजिकाश्च वर्तन्ते तेषां तासां वा अत्र उपस्थितिः दरीदृश्यन्ते। यथा सारंगढ़ मण्डलान्तर्गतस्य संयोजकाः डॉक्टर दिव्येश्वर शास्त्री महोदयाः, अथ च कोरबा मण्डलान्तर्गतस्य संयोजिका श्रीमती निशा चंद्रा महोदया, अशोक नाइक महोदयाः अत्र विराजन्ते। इतोपि मुंगेली मण्डलान्तर्गतस्य ये डॉक्टर राम बाबू मिश्र महोदयाः, अथ च अन्येपि अस्माकं श्रोतारः बान्धवाः मनोज वैष्णव महोदयाः अत्र विराजन्ते, विकास महोदयाः, ईश्वरी महोदयाः दुर्गमण्डलान्तर्गतस्य। इतोपि समेपि अत्र आचार्याः वेद महोदयाः अत्र विराजन्ते। अहं समेषाम् आचार्याणां श्रोतॄणाम् अथ च संस्कृतानुरागिणां संस्कृत महोत्सवे अत्र आभासिकपटलमाध्यमेन पौनः पौन्येन नितरां स्वागतम् आचरामि, अभिनन्दनं व्याहरामि। भवतां समेषां स्वागतं वर्तते आचार्याः। वयं समवेताः संस्कृत शिक्षकानां संभाषण प्रतियोगिता। वस्तुतस्तु अस्याः प्रतियोगितायाः वैशिष्ट्यमस्ति अस्माकं शिक्षकानां मुखे संस्कृतस्य प्रभावः कथं वर्तते एतत् सर्वं मनसि निधाय इयं प्रतियोगिता स्थापिता प्रकल्पिता च। अतएव अत्र अधुना अस्माकं पुरस्तात् विराजमानाः सर्वेपि शिक्षकाः वर्तन्ते। अत्र एवं न विभावनीयं न चिन्तनीयं वा कः प्रथमः कः द्वितीयः कः तृतीयः इति। अत्र एवं चिन्तनीयं मम मुखे संस्कृतस्य का स्थितिः वर्तते, मम मुखे संस्कृतस्य कथं प्रभावः अस्ति, एतत् सर्वम् अत्र वक्तव्यं। 5 निमेषान्तर्गते एव स्वकीयं वाक्यं वक्तव्यम्। अतएव निवेदयामि यस्मिन् कस्मिन्नपि विषये भवन्तः वक्तुं शक्नुवन्ति। अतएव यस्मिन् कस्मिन्नपि विषये विचार्य 5 निमेषान्तर्गते एव स्वकीयं वाक्यमत्र उपस्थापनीयं वर्तते। अत्र अध्यक्षरूपेण अहं प्रार्थयामि प्रोफेसर महेशचंद्र शर्मा महोदयाः अस्याः सभायाः अध्यक्षं निर्वक्ष्यन्ति। अहं कार्तज्ञं प्रार्थयामि। आचार्याणाम् अत्र उपस्थितिः वर्तते। एतेषां सन्निधौ यत्र कुत्रचित् त्रुटिर्भवति चेत् आचार्याः सम्यक् संशोधयिष्यन्ति इति मे विश्वासः। अपि च आदौ अहम् अत्र विराजमानाः सन्ति यथा शिक्षकाणां सूची अत्र समागता, तेषु नमो नमः। प्रणाम। प्रणामाः। अत्र विराजमानाः कोरबा मण्डलान्तर्गतस्य श्री मनोज कुमार वैष्णव महोदयाः अत्र सन्ति। एतेषां वैष्णव महोदयानां स्वागतं वर्तते, अभिनन्दनं वर्तते आचार्याणां। भवन्तः आगत्य अत्र अस्मिन् कार्यक्रमे अस्यां प्रतियोगितायां वा भागं स्वीकुर्वन्तु, गृह्णन्तु इति, अथ च स्वकीयं वाक्यम् उपस्थापयन्तु इति। आचार्याः वैष्णव महोदया। अस्तु महोदय।
महतः हर्षस्य विषयः अस्ति यत् छत्तीसगढ़ संस्कृत शिक्षा सेवा संस्थानस्य 15 दिवसात्मकं संस्कृत महोत्सवं चलति। महोत्सवस्य अद्य चतुर्थः दिवसः अस्ति। आभासीय पटल माध्यमेन योजयन्ति सर्वे विद्वांसः, विदुषीः, अध्यापकाः, अध्यापिकाः, शास्त्रीवर्याः, आयोजकाः च भवतां सर्वेषां हार्दं स्वागतं वर्तते। सर्वेषां प्रणमामः करोमि। संस्कृत भाषा अस्माकं देशस्य न अपितु विश्वस्य प्राचीनतमा भाषा अस्ति। संस्कृत भाषा सर्वभाषाणां जननी अस्ति। संस्कृत भाषा सुरसा, सुबोधा, सरला च अस्ति। नैव क्लिष्टा न च कठिना। संस्कृत भाषा भारतीय दर्शनादिकानां प्रसारिका अस्ति। सर्वे प्राचीनग्रन्थाः चत्वारो वेदाश्च संस्कृत भाषायामेव सन्ति। संस्कृत भाषैव भारतस्य प्राणभूता भाषा अस्ति। प्राचीनकाले सर्वे एव भारतीयाः संस्कृत भाषाया एव व्यवहारं कुर्वन्ति स्म। कालान्तरे विविधाः प्रान्तीयाः भाषाः प्रचलिताः अभवन्, किन्तु संस्कृतस्य महत्त्वम् अद्यापि अक्षुण्णं वर्तते। अस्माकं संस्कृतिः संस्कृतेव निहितः। अतः सर्वे संस्कृतानुराग्याः हृदयसि मनसा निवेदनं करोमि, संस्कृतस्य प्रसाराय प्रचाराय च सततं समयस्य दानं कुर्वन्तु। धन्यवादः। धन्यवादाः महोदयाः, वैष्णव महोदयाः। एकं निवेदनं वर्तते, यदपि वक्तव्यम् अत्र स्वकीयं वीडियो ऑन कृत्वा वक्तव्यमिति निवेदनमस्ति। भवन्तः सर्वे जानन्ति एव, अतः एव वीडियो ऑन कृत्वा वदन्तु इति प्रार्थना। अग्रे कः वक्तुम् इच्छति इति वस्तुतः मम नाम अत्र अन्येषामपि नामानि तु सन्ति, किन्तु यः इच्छति सः अत्र वक्तुं शक्नोति। यतोहि यथा वयं विचारयामः स्म, तत् विचारयामि अहं, यथा अहं विचारयामि स्म तथा नासीत् अत्र। अत एव ये वक्तुं शक्नुवन्ति स्वकीयं नामोच्चारणं कर्तुं शक्नुवन्ति। एते महोदयाः, आचार्याः, धन्यवादाः। स्वकीयं परिचयम् उपस्थाप्य वदन्तु इति। सर्वेभ्यो नमो नमः। समुपस्थिता अध्यक्ष महाभागाः, अहं वेदप्रकाशः दिल्ली पब्लिक स्कूल भिलाई मध्ये संस्कृतं पाठयामि। महोदयः, सर्वेभ्यो मित्रेभ्यो च मम प्रणामाः। अत्र केवलं भाषणस्य आवश्यकता नास्ति, कि संस्कृतं प्रति छात्रेषु रुच्युत्पन्नं कथं भविष्यति इति एव चिन्तनीय विषयः वर्तते। संस्कृतं प्रति छात्राः उदासीनः कथं भवन्ति, वयम् अध्यापकाः एव अस्य कृते उत्तरदायिनः स्मः। यथा दृश्यते एतादृशः कार्यक्रमः प्रचलति, किन्तु अत्र कति शिक्षकाः समावेताः सन्ति? केवलं 16 या 20 एव। यद्यपि समस्त छत्तीसगढ़ प्रान्ते 1000 अत्यधिकं विद्यालयाः सन्ति, पुनरपि केवलं 16-20 एव अध्यापकाः अत्र समावेताः। एतत् महत् दुःखस्य विषयः वर्तते। महोदयाः, संस्कृतं प्रति छात्रेषु रुच्युत्पन्नं कथं भविष्यति इति एव चिन्तनीयः विषयः वर्तते। वयं शिक्षकाः एव उत्तरदायिनः। यदि वयं संस्कृतेन वार्तालापं न करिष्यामः, तर्हि छात्राः कथं वार्तालापं करिष्यन्ति? यदि वयं सर्वे जानीमः कि संस्कृतम् एव सर्वासां भाषाणां जननी वर्तते, एतत् सत्यं, किन्तु समाजे दृश्यते, वयं पश्यामः
यदि कापि जननी मृता भवति तर्हि तस्याः पुत्र्यः ये भवन्ति तेषाम् अवस्था कथं भवति? समाजे ते कीदृशा भवन्ति? अनाथाः भवन्ति। किन्तु अत्र विपरीतः एव दृश्यते। संस्कृतं तु सर्वासां जननी, संस्कृता मृता, किन्तु अत्र ये पुत्राः पुत्र्यः सन्ति, यथा आङ्ग्लभाषा, हिन्दीभाषा, तमिल, उड़िया एताः सर्वाः भाषाः निरन्तरं प्रतिदिनं दैनन्दिनम् उन्नतिं कुर्वन्ति, किन्तु संस्कृतभाषा दिनातिदिनं प्रतिदिनं अधोगतिं प्रति गच्छति। छात्रेषु रुचि उत्पन्नं कथं भविष्यति? एतद् महद् विषयः अस्ति अत्र। तो एतेषां कृते किं करणीयं वर्तते? सर्वप्रथमं संस्कृतस्य प्रश्नपत्राणां निर्माणं छात्रानुसारं भवेत्। केचन अध्यापकाः भवन्ति, ते किं कुर्वन्ति? कठिनातरम् अत्यधिकं कठिनं प्रश्नपत्राणां निर्माणं कुर्वन्ति, येन छात्राणाम् अंकाः न्यूनाः आगच्छन्ति। यतः न्यूनाः आगच्छन्ति, अतः छात्राः संस्कृतं प्रति उदासीनाः भवन्ति। यदा कदा अध्यापकाः गृहकार्यं यच्छन्ति, कथयन्ति, भो बालकाः, श्वः बालकशब्दस्य रूपाणि स्मरणं कृत्वा आगच्छन्तु। किम् अन्यस्मिन् दिवसे अध्यापकः तेभ्यः बालकेभ्यः तत् शब्दस्य स्मरणं करोति? सर्वप्रथमम् अध्यापकाः एव स्मरणं कुर्वन्तु। यदि अध्यापकाः एव शब्दरूपाणां स्मरणं न करिष्यन्ति, तर्हि छात्राः कथं स्मरणं करिष्यन्ति? यदा कदा अहं विद्यालये वदामि, मम कक्षासु अपि अहं वदामि, ते छात्राः 5 पलेषु अर्थात 5 सेकंड में केवलं किं शब्दस्य रूपाणि कः श्रावयिष्यति? सर्वे छात्राः अन्योन्यं पश्यन्ति, किन्तु तेषां कृते सर्वप्रथमम् अहमेव वदामि, श्रीमन्तु छात्राः 5 निमिष मात्रेण अर्थात 5 पल केवल 5 मिनट 5 सेकंड में ही किं शब्दस्य रूपं कथं भवन्तः वदिष्यन्ति। तो अहं कथयामि, सर्वप्रथम अहं वदामि, कः कौके कं कोकान् केन काव्यं कैकस्मिन् काव्यं कैव कस्मात् काव्यं कैव कस्य कयोकेषां कस्मिन् कयोकेषु। सर्वे छात्राः करतलध्वनिं कृत्वा अध्यापकस्य अपि उत्साहवर्धनं कुर्वन्ति। किन्तु अहं पुनः छात्रान् कथयामि कि भवत्सु कः एतादृशं श्रावयिष्यति? 5 या 10 पलानि अहं भवद्भ्यः यच्छामि, तदनन्तरं छात्राः 1 2 3 4 छात्राः अवश्यमेव श्रावयन्ति। तो तेषां कृते वयमपि करतलध्वनिं कुर्मः। एकं प्रश्नं वर्तते कि अस्माकं विद्यालयः आङ्ग्लभाषायाः वर्तते। अत्र हिंदी भाषा संस्कृत भाषा च उभौ भाषे 10म्यां 9म्यां कक्षायां नैव पठन्ति छात्राः। केवलम् अनिवार्य विषय तत्र नास्ति, ऐच्छिक विषय वर्तते। अस्माकं विद्यालये 11 वर्गाः एकस्मिन् कक्षायां सन्ति, किन्तु केवलं 2 अथवा 3 वर्गाः एव हिंदी भाषायाः छात्राः वर्तन्ते। केवलं हिंदी 2 वर्गे अथवा 3 वर्गेषु एव छात्राः पठन्ति। 8 वर्गेषु छात्राः संस्कृतं पठन्ति इति अस्माकं कृते हर्षस्य विषयः वर्तते। 11 वर्गाः भवन्ति, किन्तु 8 वर्गाः संस्कृतं पठन्ति। आङ्ग्लभाषायाः माध्यमं वर्तते मम विद्यालयः, तथापि संस्कृतं प्रति छात्रेषु रुचिः अस्ति। तो सर्वप्रथमं वयमेव अस्य कृते यत्किञ्चित् कर्तुं शक्नुमः, तदेव उत्तमं भविष्यति इति मम विषयः। ओम शान्तिः। धन्यवादाः वेद महोदयाः, आचार्याः, वेदप्रकाशाः। भवताम् उपस्थितिः, भवतां विचारधारा, अथ च अधुना वर्तमाने संस्कृतविषयिणीं चर्चाम् अधिकृत्य आश्रित्य भवद्भिः कथितं तत् सत्यमस्ति। सानन्देन सोत्साहेन स्वकीयं वाक्यम् उपस्थापितवन्तः भवन्तः।
अहं सकार्तज्ञं भवतां कृते सन्यवादं वितनोमि आचरामि धन्यवादाः। एवमेव अग्रेपि धन्यवाद महोदय। कार्यक्रमे भवताम् उपस्थितिः स्यात्। एवमेव सर्वान् प्रेरयन्तु इति मम निवेदनमिति। आचार्याः धन्यवादाः। अत्र विराजमानाः सन्ति मुंगेली मण्डलान्तर्गतस्य ये सदस्याः संयोजकाश्च डॉक्टर रामबाबू मिश्र महोदयाः। अहं प्रार्थयामि अधुना स्ववाक्यम् उपस्थापयन्तु। सर्वेभ्यः नमो नमः, प्रणमामि। दयनीय स्थिति तो संस्कृत की है ही है, लेकिन आज छोटा सा प्रयास कर रहा हूं सुनाने का आप लोगों को। आज विश्व प्राकृतिक संरक्षण दिवस अवसर है। संस्कृतं भाषणं सर्वेभ्यः नमो नमः। अद्य अस्माकं विद्यालये विश्व प्राकृतिक संरक्षण दिवसस्य अवसरः आचर्यते। प्रकृति अस्माकं जीवनस्य आधारः अस्ति। वयं यत् पश्यामः, वृक्षाः, जलं, पर्वताः, वायुः, पशवः, पक्षिणः च सर्व प्रकृतेः अंशः अस्ति। किन्तु अधुना नात्काले मानवः स्वार्थेन प्रकृतेः दूषणं करोति। वृक्ष छेदनम, जल प्रदूषणम, वायु प्रदूषणम च वर्धते। एतेन कारणेन जलवायु परिवर्तनम, प्रलयः, ताप वृद्धि च दृश्यते। अतः अस्माभिः प्राकृतिक संरक्षणं कर्तव्यम्। वयं वृक्षान् रोपयाम, जलं रक्षाम, ऊर्जा संरक्षणं कुर्मः। ऊर्जा संरक्षणं कुर्मः। प्लास्टिक उपयोगं त्यज्याम। अपशिष्टं सम्यक् पद्धत्या विसर्जयेम। प्रकृतिः रक्षति रक्षिता इत्युक्तिः सत्यं वदति। यदि वयं प्रकृतिं रक्षामः तर्हि सा अपि अस्मान् रक्षति। अतः वयं प्रतिवर्षं जुलाई मासस्य 28तमे दिनाङ्के विश्व प्राकृतिक संरक्षण दिवसः इति आचरामः। एषः दिवसः अस्मान् स्मारयति यत् प्रकृति संरक्षणं न केवलम् उत्तरदायित्वम् अपितु धर्मः अपि अस्ति। धन्यवादः। प्रकृतिं रक्षामः, जीवनं रक्षामः। धन्यवाद। धन्यवादाः मिश्र महोदयाः। भवतां यः विषयः निर्धारितः जलवायुम् अधिकृत्य आश्रित्य सम्यक्तया भवद्भिः भाषितं कथितं च, तदर्थं सकार्तज्ञं धन्यवादम् आचरामि। धन्यवादाः मिश्र महोदयाः। अत्र तथैव विराजमानाः सन्ति कोरबा मण्डलान्तर्गतस्य श्री रामचरण साहू महोदयाः। आं महोदय, श्री रामचरण साहू महोदयाः सन्ति। आम महोदय, सर्वेभ्यो नमो नमः। आमां स्वागतम्। आम्, अहं रामचरण साहू कोरबा मंडलान्तर्गते कार्यरतो अस्मि। महती हर्षस्य विषयः अस्ति छत्तीसगढ़ संस्कृत भारत्याः अद्य चतुर्थं येन केन प्रकारेण चलामः। अद्य आभासी माध्यमे यः विद्वांसः विराजमानः ते सर्वान् अहं शरणं स्मरणं करोमि। एतत् प्रसूतस्य सकाशात् अग्रजन्मः स्वं स्वं चरित्रं शिक्षयन् पृथिव्याः सर्वमानवाः। संस्कृतभाषा आप्राचीनकालात्
भारतीयकलायाः संस्कृत्याः सभ्यतायाः दर्शनस्य विज्ञानस्य गणितस्य इतिहासस्य तन्त्रज्ञान विषयाणाम् अभिव्यक्ति माध्यमेन वर्तते। भाषाणां जननी संस्कृतम् अस्माकं भारती वैदिक संस्कृति संस्कृत भाषाश्रिता संस्कृत भाषा विकासेन अस्माकं संस्कृतिं रक्षणं भविष्यति। अतः संस्कृत भाषायाः पठन पाठनं प्रति ध्यानम् आवश्यकम्। वर्तमाने यस्मिन् विद्यालये सुविधा अस्ति तत्र पठनम् अवश्यं कर्तव्यम्। यत्र सुविधा नास्ति तत्र संस्कृत भाषां प्रति अनेक यदि अस्माकं भवतां ध्वनिविच्छेदः जायते अधुना, ध्वनिः नैव श्रूयते। महोदयाः, उदरपूर्णं कुर्वन्ति। यद्यपि तेषु अनेकाः विद्यालये न्यूनाः अल्पपठिताः पूर्त्यर्थं येन केन प्रकारेण ते स्वाध्यायं कृत्वा स्वव्यापारं पुरोहितकर्मणम् आचरन्ति, यो अस्माकं समाजेन दत्तम्। इदं विनम्ना अस्माकं संस्कृति उच्च भावयुक्ता, अस्माकं ग्रन्था विशेष आदरणीया अस्ति, किन्तु वयं सर्वे तस्मिन् विषये ध्यानं न दातव्यम्। तदा अस्मान् संस्कृति भाषाम् अवश्यं पठितव्यम्। जगति विद्वांसः जानन्ति तस्य महत्त्वं, वयं विस्मृताः। उत्तिष्ठ संस्कृतस्य विकासाय परिवर्धनाय सन्नद्धो भूत्वा प्रयत्नं कुरु। संस्कृतं न मृताः न विलुप्ताः। ये विदेशिनः अस्माकं संस्कृतेः महत्त्वं जानन्ति ते अस्माकं संस्कृतम् आधारित्य पठनं पाठनं कुर्वन्ति। ते संस्कृतं पठन्ति, पाठयन्ति, पठिष्यन्ति, किन्तु अस्माकं देशे तेन विलुप्ता जाता। ध्यानं न दातव्यं। तेषु गमिष्यन्ति अस्माकं संस्कृतिं च। ग्रीक लैटिन साहित्यद्वयमपि मेलित्वा तुलना क्रियते चेत् अपि तत् संस्कृत भाषा साहित्यं समानं भवितुं नार्हति। अतएव भारतस्य संविधाने संस्कृत भाषायाः स्थानं विशेषतः कल्पितम् अस्ति। अद्य वयं येन केन प्रकारेण जिस संस्कृतस्य माध्यमेन जीवन परिवार पालनेन कुर्मः, तर्हि आवश्यकम् अस्ति संस्कृत रक्षणं, संस्कृत विषयस्य वर्धनाय संस्कृत पठनं पाठनं वयं सर्वे कर्तव्याः इति। शुभं सत्यमेव जयते। जयतु भारतं, जयतु संस्कृतम्। धन्यवादाः रामचरण महोदयाः। भवतां विचारः संस्कृतविषये वर्तते, अत्युत्तमम्। अहं पुनः प्रार्थयामि आचार्यान् सर्वान् शिक्षकान् च, यदस्ति बुद्धौ
यदस्ति मुखे तदेव अत्र उपस्थापनीयम्। यत्र कुत्रचित् दृष्ट्वा लिखित्वा न वक्तव्यमिति मम विशेषरूपेण प्रार्थना वर्तते। अतएव साक्षात् वीडियो ऑन कृत्वा अध्यक्ष महोदयाः अत्र विराजन्ते, तान् दृष्ट्वैव वक्तव्यं, येन विशेषरूपेण अस्माकं संस्कृतविषये का गतिः वर्तते, स्थितिः वर्तते, तत्सर्वं वयं सम्यक् करिष्यामः इति। अधुना सारंगड मंडलांतर्गतस्य संयोजकाः सन्ति श्री दिव्येश्वर शास्त्री महोदयाः। आगच्छन्तु आचार्याः। धन्यवादः महोदय। समयाभावेन अहं प्रथमं इच्छां कृतवान् अस्मि। यो जागारः तं ऋचः कामयन्ति, यो जागारः तं शामानयन्ति। अद्यत्वे मञ्चे विराजमानाः, पटले विराजमानाः अस्माकम् अध्यक्षवर्याः, ये महाभागाः मम गुरु अपि अस्ति शोधकार्ये। अन्ये च अस्माकं मण्डले अस्त्रपटले विराजमानाः संयोजक महाभागाः डॉक्टर मनीष शर्मा, अन्ये चापि समुपस्थिताः विद्वद्वरेण्याः विदुष्यः वर्याः सर्वान् अहं नमामि, अभिनन्दनं च करोमि, स्वागतं च करोमि। बहु शोभनं विषयम् अद्य अस्माकं मध्ये उपस्थापितम् अस्ति महोदयेन। राज्य संस्कृत सेवा संस्थान द्वारा सम्प्रत्यहम् इदानीं मम मण्डलम् अस्ति सारंगड मण्डलं, तथापि अहं रायगढ़ मण्डलान्तर्गते धरमजयगढ़ जिला प्रशिक्षण संस्थाने इदानीम् अहं प्रशिक्षण कार्यक्रमे अस्मि। अत्र षष्ठी कक्षायाः नूतनं यत् पाठ्यपुस्तकं निर्मितम् अस्ति दीपकमिति, तत्र अहं प्रशिक्षकरूपेण अत्र उपस्थितो अस्मि। संस्कृत भाषायाः प्रचारं प्रसारं च कथं भवेत्, एतं विषयम् अवलम्ब्य अहं स्वविचारम् उपस्थापयामि इति। भवन्तः सर्वे जानन्ति, सम्प्रति संस्कृत भाषां बहु अल्पाः जनाः सम्भाषणं कुर्वन्ति, भाषन्ति च। संस्कृतम् अहं कथं पाठयामि, कथं च छात्रान् प्रेरयामि, तद्विषये अहं वदामि। अहं यत्र कुतपि गच्छामि संस्कृतेन एव केवलं वदामि। यदि अहं कक्षायां भवामि, आङ्ग्लभाषायाः शिक्षकः, हिन्दीभाषायाः शिक्षकः, विज्ञान विविध भाषायाः शिक्षकः मां संस्कृतेनैव नमस्कारं करोति, नमो नमः आचार्य इति वदति, तद् मम स्वस्य प्रभावः। यतोहि अहं संस्कृतज्ञो अस्मि, अनवरतं संस्कृतं वदामि। कक्षायाम् अहं स्वयं नियमं निर्मापितवान् अस्मि, कोऽपि छात्रा वा मां हिंदी भाषया संभाषणं न करिष्यति। एवम् अहं बलात् न करोमि, प्रेरणया करोमि। सर्वे मां नमो नमः इति वदन्ति, सर्वे प्रसन्नमुद्रायां संस्कृतं वदन्ति। अहं कक्षायाम् एकं नियमं कृतवान् अस्मि छात्राणां कृते, भवन्तः यत् किमपि जानन्ति हिंदी भाषायां वदन्तु, अहं संस्कृतेन वदामि इति। सर्वे मां प्रतिदिनं हिंदी भाषायां पृच्छन्ति, अहम् अदृष्ट्वा न कुत्रचिदपि कृत्वा अनवरतं तेषाम् उत्तरं ददामि। द्वितीयं प्रश्नम् अहं छात्रान् करोमि, यत्र कुत्रापि भवन्तः नवमी कक्षायाः, दशमी कक्षायाः, एकादशी कक्षायाः, द्वादशी कक्षायाः वा संस्कृतेन यानि धातुरूपाणि सन्ति, यानि शब्दरूपाणि सन्ति, कुत्रचिदपि मां प्रष्टुं शक्नुवन्ति। ते मां प्रश्नं कुर्वन्ति, अहम् अदृष्ट्वा स्वस्मृत्याम् एव उत्तरं प्रददामि। तेन छात्राः अत्यन्तं प्रभाविताः भवन्ति। मम पाठनस्य विषयः अस्ति संस्कृत प्रचाराय प्रसाराय च। अहम् एकदिनं पुस्तकं पाठयामि, द्वितीयं दिनं व्याकरणं पाठयामि, तृतीयं दिनं सप्तदिवसेषु तृतीयं दिनं संस्कृत शिक्षणं भवति। संस्कृत भाषायाः गीतं कथां च श्रावयामि। संस्कृत भाषायाः यद् गीतम् अस्ति तद् फिल्म चलनेन, फिल्म ध्वनिना यद् गीयन्ते, अहं तं चलनम् अनुसृत्य गायनं करोमि। धातुरूपाणां शब्दरूपाणाम् अपि अहं गीतमाध्यमेन श्रावयामि। बहुधा अहं
संस्कृत गीत रचनां कृतवान् अस्मि, हिंदी भाषायाः रचनां कृतवान् अस्मि। अनेकेषु क्षेत्रेषु केवलं संस्कृतम्। इदानीम् अहं जांजगीर जिला प्रशिक्षण मध्ये अपि प्रशिक्षणाय गतवान् आसम्। अस्य पश्चात् पेंड्रा डाइट इति मध्ये तत्रापि अहं संस्कृत प्रशिक्षणाय, कला शिक्षायाः प्रशिक्षणाय, योग शिक्षायाः प्रशिक्षणाय, संस्कृत भाषायाः तत्र अहं गत्वा यद् ध्वजं भवति तत्र स्थापित्वा आगतवान् अस्मि। संपूर्ण रायगढ़ मंडली, संपूर्ण सारंगढ़ मंडल अपि सर्वे अपि यदि संस्कृतेन जानन्ति चेत् कुत्र अस्ति दिव्येश्वर शास्त्री इति प्रश्नं कुर्वन्ति। अहं किमर्थं वदामि, भवन्तः सर्वेपि विद्वांसः, संस्कृतज्ञाः, संस्कृतस्य शिक्षकाश्च तथा प्रयत्नं कुर्वन्तु। इदानीम् अहं धरमजयगढ़ डाइट मध्ये अस्मि, प्रशिक्षण केन्द्रे अस्मि। तत्र सर्वेपि हिंदी भाषायाः शिक्षकाः, संस्कृतज्ञाः सर्वे अपि संस्कृतं श्रोतुम् इच्छन्ति। तादृशम् अत्र वातावरणं निर्मापितवान् अस्मि। संस्कृताय पठामि संस्कृतं नित्यं, यत् श्लोकम् अस्ति, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं नित्यं, वन्दे संस्कृत मातरम् इति यत् श्लोकम् अस्ति, सा भावना मम हृदये अस्ति। अनवरतं संस्कृतम्, अनवरतं सम्भाषणम्, अनवरतं प्रशिक्षणम्। अधुनातः अहं पंचसु मंडलेषु गत्वा संस्कृत प्रचाराय प्रसाराय च प्रयत्नं कृतवान् अस्मि। तथा च अहं ये केपि अज्ञाः सन्ति, एकाम् अन्यां विशेषतां वदामि। अस्माकं विद्यालयस्य प्राचार्यम् अहं कथयामि। ये छात्राः आङ्ग्लभाषा न जानन्ति, विज्ञान विषये रुचिं न नयन्ति, गणित विषये रुचिं न नयन्ति, ये किं कथयन्ति, अध्ययन क्षेत्रे अल्पमतयः सन्ति, ताम् अहं स्वीकरोमि। तान् छात्रान् अहं स्वीकृत्य संस्कृतं पाठयामि, संस्कृताय निर्माणं करोमि। मम विद्यालयेषु अहं 10 वर्षपर्यन्तं संस्कृतं पाठयामि। प्रतिवर्षं 100% अंकाः, 100% अंकाः सर्वे छात्राः आनयन्ति। उत्साहम् अहम् अस्माकं मण्डले, अस्माकं जनपदे ये संस्कृतज्ञाः सन्ति, ये संस्कृत मध्ये 80% वा अंकाः ये छात्राः प्राप्नुवन्ति, तान् सर्वान् अपि प्रमाणपत्रं दत्वा अहम् उत्साहवर्धनं करोमि, सम्मानं च करोमि। सर्वेभ्यः छात्रेभ्यः गीता इति पुस्तकं प्रदाय उत्साहवर्धनं करोमि च। अध्यापकान् अपि गीता पुस्तकं, रामायण पुस्तकं दत्वा उत्साहवर्धनं करोमि। संस्कृताय पूर्णरूपेण मम निष्ठा श्रद्धा च अस्ति। संस्कृताय एव जीवनम् अस्मि। सम्पूर्ण जीवनम् अहं संस्कृताय कार्यं करोमि। संस्कृते गीत नृत्यं वा संस्कृतेन एव भवति, नाटकम् अपि संस्कृतेन भवति, कथावाचनम् अपि संस्कृतेन भवति, सर्वं संस्कृतम् इति मम प्रयासः, प्रयत्नः च चलति। अहं सर्वान् नमामि, अहं सर्वान् प्रार्थयामि। अध्यापकान्, अध्यापिकाभ्यश्च सर्वेपि संस्कृतज्ञाः सन्ति, सर्वे संस्कृतं पाठयन्तु, स्वयं पठन्तु। यदि स्वयं न वक्ष्यन्ति, स्वयं संस्कृतेन वार्तालापं न करिष्यन्ति, छात्राः कदापि अपि प्रेरिताः न भविष्यन्ति। अवश्यमेव संस्कृतं वदन्तु, शुद्धं वा अशुद्धं वा, कथमपि भवन्तः संस्कृतेनैव सम्भाषणं कुर्वन्तु इति मम प्रेरणा अस्ति। संस्कृत भाषा वैदिक भाषा अस्ति, वेदानां भाषा अस्ति, ईश्वरीय भाषा अस्ति। सर्वे विद्वद्वर्याणां संस्कृत भाषा सरस्वत्याः दिव्या भाषा अस्ति। समयम् अधिकं खलु जायते। सर्वान् प्रणमामि। अस्माकं अध्यक्षवर्यान्, अस्माकं संयोजक महाभागाय, अन्येषापि विद्वद्भ्यः, विदुषेभ्यश्च मम बारं प्रणामम् अस्मि। अहम् आगामी समये संस्कृताय कार्यं करोमि। तदर्थं सर्वेभ्यो धन्यवादः। सर्वेषाम् आशीर्वादं, शुभकामना च मम उपरि स्यात् इति धन्यवादः। एवम् उक्त्वा अहं विरमामि। ओम शान्तिः शान्तिः। धन्यवादाः दिव्येश्वर महोदयाः। भवतां व्यवहारः संस्कृते भवति, तदनुगुणं विद्यालयेषु अन्यत्रापि शिक्षकाणां मध्ये यत्र कुत्रचित् भवन्तः मिलन्ति चेत् संस्कृतेन वदन्ति, छात्रान् प्रेरयन्ति, अध्यापकान् तथैव वदन्ति। एतदर्थं विशेषरूपेण धन्यवादार्हाः भवन्तः एवमेव आचरन्तु इति निवेदनं। भूरिशः धन्यवादाः।
किन्तु एकम् इतोपि निवेदनं वर्तते भवतां, यथा भवन्तः आचरन्ति, यथा भवन्तः वदन्ति, तदनुगुणेन एकं लक्ष्यमपि स्वीकुर्वन्तु। अहम् एकस्मिन् मासे छात्रद्वयं, छात्रत्रयं वा पञ्चकं छात्रं वा अग्रे तत्र सारयिष्यामि, अग्रे तेषां वर्धनं करिष्यामि वा इति। यदि एतादृशं लक्ष्यम् धन्यवाद। अधिकृत्य भवन्तः चलिष्यन्ति चेत् एकस्मिन् वर्षे अहं स्वीकर्तुं शक्नोमि 20 छात्राः इतोप्यधिकाः 30 छात्राः एकस्मिन् वर्षे सुयोग्याः भवितुमर्हन्ति। अत एव इतोपि ओम कश्चन महोदय एकम् अन्यं निवेदनम्। ओम महोदय एकं अहम् अधिकं तु न वदामि, समयं नयामि। मम सर्वे अपि संस्कृत छात्राः महाविद्यालयेषु कालेज् मध्ये पठन्ति। अहं प्रतिवर्षं महाविद्यालयं छात्रान् प्रेषयामि। एतद् गौरवम् अस्माकं रायगढ़ मण्डले 20-30 वा विद्यालयेषु सर्वत्र संस्कृतं प्रचलन्ति। एवं वयं चेष्टां कृतवन्तः। एकादशी शोभनं कक्षायां, द्वादशी कक्षायाम् अहं शोभनं 2010 इति पर्यन्तं संस्कृतं चालयामि इति। धन्यवादः। महान् प्रयासः वर्तते। एवमेव अग्रे सारयन्तु इति निवेदनं। शोभना, अयं समसामयिकविषयम् अधिकृत्य भवन्तः उक्तवन्तः, तदर्थं धन्यवादार्हाः। अधुना कोरबा मण्डलान्तर्गतस्य संयोजिका सन्ति अत्र श्रीमती निशा महोदया। अहं प्रार्थयामि अधुना महोदयाम् अत्र स्वकीयं विषयम् उपस्थापयन्तु। नमो नमः। धन्यवादः महोदय। सदाशिवसमारम्भान् शङ्कराचार्यमध्यमान् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां, वन्दे गुरुपरम्पराम्। अद्य अस्मिन् कार्यक्रमे आभासी पटले उपस्थितः आदरणीय अध्यक्ष महोदयः महेशजी, आदरणीय मनीष शर्मा जी, सचिव छत्तीसगढ़ शिक्षा संस्थान, संस्कृत सेवा शिक्षा संस्थान, एवं समस्त शिक्षक विदुषी च अहं सर्वे चरणकमलेभ्यो प्रणमामि। अद्य मम विषयवस्तु संस्कृतम् आश्रिता। वर्तमान समये अहं पश्यामि यत् भारतवर्षस्य संस्कृति अपि विलुप्तं प्राय अस्ति, अथवा अहं कथयितुं शक्नोमि अल्पं भवति। यत् अहं कश्चित् दुर्घटनाम् अपि अहं सर्वेषां ध्यानम् आकर्षणं कुर्वामः यत् एकः स्त्री राजा रघुवंशी काण्ड एतत् दुर्घटनास् कारणः किम्? यत्र नार्यस्तु पूज्यन्ते रमन्ते तत्र देवता। भारतभूमस्य इदं वाणीम् इदम् उक्तिम् अस्ति। एतत् दृशि भारतवर्षे एतत् प्रकारेण घटनाक्रम अस्माकं सर्वे नारी जातिं अपमानम् अहम् अनुभवामि। एतत् कारणतः अहं चिन्तनं करोमि यत् संस्कारस्य तस्य स्त्रिये संस्कारस्य अभावः, आधारस्तम्भे संस्कारस्य अभावः जातः। वयं तस्य परिवारः यदि सा स्त्रीं संस्कारशीलं कृतवन्तः तादृशी दुर्घटना न संभवति। तेन कारणेन वयं सर्वेषां शिक्षकानां ध्यानम् आकर्षणं कुर्वन्तं यत् संस्कृत भाषा माध्यमेन वयं सर्वे मिलित्वा अद्य वर्तमान समयस्य समाजस्य मूल कारणं मूल दुर्दशा दूरं कृतवन्तः। वयं सर्वे मिलित्वा शपथ ग्रहणं कुर्वामः। सर्वे भारतवर्षं पुनः विश्वगुरु स्थापयामः। पुनः संस्कृतम् अस्माकं संस्कृतिं च भारतवर्षस्य प्रत्येक गृहे
ध्वनि सम्यक् न आयाति। ध्वनि स्पष्टं न आयाति महोदय, स्पष्टतया वदतु। हाँ, क्षम्यतां, किसी का कस्मिन् कॉल को क्या बोलेंगे संस्कृत में? दूरवाणीं, जंगम दूरवाणीं मम कालः एकः कॉल को क्या कहेंगे मैं नहीं समझ पा रही हूँ। सर्वेषां धन्यवादः। मम एकः कालः आगच्छति। दूरभाषमागतम्। दूरभाषाम् आगतम्। धन्यवादः महोदय, सर्वेषां धन्यवादः। अस्तु, सा अधुना व्यस्ताः सन्ति मन्ये। अग्रे चलामः। अत्र विराजन्ते आयुष महोदयाः। आयुष महोदयाः, जी सर। आम्, भवतां नमस्ते, परिचयः, प्रणाम। स्वकीयं परिचयम् उपस्थाप्य वदन्तु विषयम्। वीडियो सर ऑन। मैं हिंदी में बोल सक न न न हिंदी में अत्र बोल सकते हैं? न न न अत्र संस्कृत महोत्सवः, संस्कृत भाषायामेव वक्तव्यम्। अशुद्धं वदतु, चिन्ता नास्ति। मम मम नाम आयुष शर्मा अस्ति। मम संस्कृत महाविद्यालय BA क्लासिक्स चतुर्थ सेमिस्टराः पठायामि। ततो संस्कृतेन भोपालेन सह B.Ed प्रथम सेमिस्टरः वर्तते। मम संस्कृत भाषायाः त्वं थोड़ा थोड़ा आता है। हाँ, वदतु वदतु, यावत् किमपि मुखे संस्कृतम् आयाति तदेव महान् आनन्दस्य अवसरः। किमपि वक्तुम् इच्छति? कुत्रचित् यत् अधीतवान्, यत्र कस्मिन् विषये अधीतवान् तदेव श्रावयन्तु। किमपि अधीतवान्? मम मम वेद वेदमेव श्रावयन्तु। यदि वेदभाष्यं तु न अधीतवान्, किन्तु संस्कृतेन यद् अधीतवान् तदेव श्रावयन्तु। नातु किमपि यत् किमपि अधीतवान्, पठितवान्, पठितवान्। जी। यत् किमपि अधीतवान् तदेव श्रावयन्तु इति वदामि। जी जी। श्रावयन्तु। मम न भवति। अस्तु, मम न भवति। अस्तु। अधुना निशा महोदया आगता। आम्, श्रीमती निशा महोदया, भवत्याः विच्छेदः आसीत्, अतएव वदन्तु, पूर्णं करोतु। पूर्णम् आसीत् मम वक्तव्यं महोदय। अस्तु, धन्यवादाः। इतोपि अत्र अस्माकं पुरस्तात् सन्ति गणेशराम महोदयाः। गणेशराम महोदयाः। ओम। आम्, आगच्छन्तु। अद्यतनीये पटलस्य अद्यतनस्य कार्यक्रमस्य अध्यक्ष महाभागाः, संचालक महोदयश्च अन्ये च मम ज्येष्ठाः सर्वे विद्वद्गणाः, अहं सर्वेभ्यः नमो नमः, प्रणामाः। मम नाम गणेशराम भगतः। अहं रायगढ़ मंडलतः लैलुंगा विकासखंडतः एकः विद्यालयः सेजस राजपुरम् इति अस्ति,
तत्र अहं व्याख्यात्री पदे पदस्थः अस्मि। सम्प्रति अहं धर्मजयगढ़ डाइट प्रशिक्षण केन्द्रम् अस्ति, तत्र प्रशिक्षकरूपेण अत्र आगतः अस्मि। मम सौभाग्यम् अस्ति यत् अस्मिन् पटले संस्कृतसप्ताह कार्यक्रमे अत्र अहम् आगतः, किमपि स्वविचारान् वक्तुम् अवसरः लब्धः। अहं ततः एकः तादृशः समाजतः अहम् आगच्छामि यत्र यस्मिन् समाजे तस्य समाजस्य नाम जनजातीय समाजः अस्ति। उरांव जनजाति इति तस्य नाम सर्वत्र सर्वे अवगच्छन्ति एव। तर्हि अहं प्रारम्भतः एव गुरुकुले अधीतवान्। मम संस्कृत संभाषणाय प्रेरणास्वरूपः श्रीमान् धनंजय शास्त्री वर्यः, यः संस्कृतभाषी अस्ति। तं महोदयम् अहं प्रणमामि। तेषां प्रेरणया अहं संस्कृतं वक्तुं किञ्चित् समर्थः अभवम्। महोदयः बहुवारं बहुप्रयत्नेन अस्मान् प्रेरणां दत्तवान्। मम एका घटना अस्ति मम जीवने। एकवारम् एकः जनः वदति, सः पटवारी इति वृत्तिं करोति स्म। सः पृष्टवान्, भवान् संस्कृतं कथं पठितवान् इति, भवान् संस्कृतं कथं जानाति। तर्हि मम मनसि शङ्का आगता, सः किमर्थं पृच्छति। तस्य आशयम् अहम् अवगतवान्। तस्य आशयः आसीत्, भवान् आदिवासी परिवारे जन्म गृहीत्वा कथं संस्कृतं पठितवान्। भवान् तु ईसाई अस्ति, कथं संस्कृतं पठितवान् इति तस्य भावः आसीत्। अहं यथा विषयान् सर्वे पठन्ति तथैव अहमपि संस्कृतं पठितवान्। अस्मिन् विषये किमपि आश्चर्यं नास्ति। तर्हि मम मनसि बारं विचारः आगतः यत् एषः तथा किमर्थम् उक्तवान्। तर्हि ये आदिवासी समुदाये जनाः भवन्ति, ते ईसाई मतावलम्बिनः भवन्ति, ते आङ्ग्लविषयं समर्थनं कुर्वन्ति, आङ्ग्लसंस्कृतिं च ते समर्थनं कुर्वन्ति। तर्हि मम मनसि प्रबलः अभवत्। अवश्यमेव जनानां मानसिकता कीदृशी अस्ति। ते चिन्तयन्ति यः आदिवासी सः ईसाई मतावलम्बी भवति। तर्हि मम पूर्वजानां संस्कारः मम आत्मनि अस्ति। अहं संस्कृतम् अधीतवान्, गौरवम् अनुभवामि। विद्यालये अहं संस्कृतमाध्यमेन पाठयितुं प्रयासं करोमि। गुरुजनानां कृपया अहम् अष्टाध्यायीं स्मरणं कृतवान् पूर्णं। काशिका पर्यन्तम् अहम् अधीतवान्। गुरुगिरिजानन्द आश्रमः अस्ति रेवल्यां सोनीपत नगरे, तत्र हरियाणा प्रान्ते। तत्र अहं काशिका पर्यन्तम् अधीतवान्। तर्हि अहं व्याकरणे रुचिं गृह्णामि। व्याकरणे मम रुचिः अस्ति। मम मित्रम् अस्ति संजय कुमार गुप्ता महोदयः। सः वारं किमपि व्याकरणे प्रश्नं करोति, तर्हि मम पुस्तकस्य उद्घाटनं भवति। नो चेत् अन्यस्मिन् सर्वस्मिन् काले पिहितानि पुस्तकानि भवन्ति। तर्हि मम प्रयासः भवति यत् प्रश्नः मम समीपे आगच्छेत्। तेन प्रश्नेन अहं स्वभाग्यम् अनुभवामि, पुस्तकम् उद्घाटयामि, पठामि। एतत् मम व्याकरणे रुचिः अस्ति। भवतां समक्षे मम एतत् सौभाग्यम् अस्ति यत् भवतां प्रेरणया, भवतां शुभाशीर्वचसा अपि च मार्गदर्शनेन अहम् अग्रे गन्तुं स्वजीवनं संस्कृतमयं कर्तुं
इच्छामि तदर्थम् अहम् आशीर्वचांसि इच्छामि अपि च अहं स्वपरिवारम् अपि संस्कृतपरिवारं कर्तुं प्रयासं करिष्यामि इति मम इच्छा अस्ति। अधिकं न वक्तुम् इच्छामि। भवतां आशीर्वचांसि एव इच्छामि। धन्यवादः। नमो नमः। धन्यवादाः श्री गणेश राम महोदयाः। भवतां यथा विचाराः सन्ति तान् सर्वान् श्रुत्वा तु अहं प्रसन्नोऽस्मि साक्षात् व्यक्तिगतरूपेण, यतोहि अनुसूचित जातिम् अधिकृत्य बहुधा भवद्भिः प्रतिपादितं, सम्यक्तया सुष्ठुरूपेण सम्यक्तया परिभाषितम्। अतएव अयं महोत्सवः संस्कृत महोत्सवः अधुना साफल्यतां स्वलक्ष्यं प्राप्स्यति इति अहं मन्ये। भवादृशाः शिक्षकाः अत्र आगत्य स्वकीयं वाक्यमत्र उपस्थापयन्ति इति अस्माकं कृते महान् प्रमोदस्य कालः वर्तते अधुना। अतएव अहं पौनः पौन्येन धन्यवादं वितनोमि, स्वागतम् आचरामि। भवन्तः आगच्छन्तु, संस्थाने आत्मानम् उपस्थापयन्तु, तथैव तद्वदेव संस्कृतपरिवारं कुर्वन्तु इति यथा भवन्तः उक्तवन्तः। धन्यवादाः आचार्याः। अधुना अन्येपि अस्माकं पुरस्तात् विराजमानाः सन्ति। दुर्गमण्डलान्तर्गते श्रुति महोदयाः सन्ति अत्र। अहं पश्यामि ईश्वरी महोदया अत्र सन्ति। अहं निवेदयामि स्वकीयम् अत्र वाक्यम् उपस्थापयन्तु इति। ईश्वरी महोदया, ध्वनिः श्रूयते? ईश्वरी महोदया, ध्वनिः श्रूयते? अस्तु, अन्येपि ये वाञ्छन्ति ते स्वकीयं वाक्यमत्र उपस्थापयन्तु इति निवेदनम्। दुर्गेश नंदनी महोदया अत्र सन्ति। अहं प्रार्थयामि भवत्याः वाक्यमत्र स्यादिति। श्रुति महोदया, आम्, स्वागतम्, आगच्छन्तु। चिन्ता नास्ति, अत्र भीति न करणीया। अत्र भवतां कृते, भवतीनां कृते एव अयं महोत्सवः वर्तते। यदि कुत्रचित् त्रुटिर्भवति चेत् वयं संशोधयिष्यामः, चिन्ता नास्ति। वयं सपरिवाररूपेण अत्र समवेताः। आम्, स्वागतम्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीमामृतात्। समस्त बंधु बांधव कृते मम प्रणामः। अहं श्रुति तिवारी, दुर्ग नगरे व्याख्याता पदे आसीत्। मम सौभाग्यमस्ति अहम् एषः अवसरः प्राप्तम्। बहु प्रयत्नं करोमि। एतस्मिन् अहं किञ्चित् भयभीतं महसूसं करोति। अहं बहु प्रयत्नं न करोमि। एतस्मिन् कारणे अहं संस्कृतं सम्यक् न वदामि, किन्तु प्रयत्ने किं न करणीयम्। मम मनसि विचारः अभवत्, अहम् अपि प्रयासं करोमि। समस्त बंधु बांधव सम्यक् संस्कृतं वदामि। अहम् अत्यन्त दुःखं महसूसं करोमि, किन्तु प्रयासं किञ्चित् प्रयासम् अवश्य करणीयम्। साफल्यतां प्राप्तम्। धन्यवाद महोदय। धन्यवादः। चिन्ता नास्ति, एवमेव वक्तव्यं। श्रुत्वा सर्वम् आयाति। सानन्देन सावधानेन शृण्वन्तु। यथा आचार्याः वदन्ति तत् सर्वं शृण्वन्तु। श्रुत्वा वाक्यानि मुखात् निर्गमिष्यन्ति। अतएव यः श्रोता भवति स एव वक्ता भवति। अतएव श्रवणे अस्माकम् अभ्यासः स्यात् आदौ, अनन्तरं मुखे आगमिष्यति। चिन्ता नास्ति। अन्येपि सन्ति अस्माकं पुरस्तात् अत्र।
ये वक्तुम् इच्छन्ति, ये शिक्षकाः वक्तुम् इच्छन्ति ते अत्र अधुना वक्तुं शक्नुवन्ति। आम्, पद्मा महोदया स्वागतम्। सर्वेभ्यो चरणकमलेभ्यो नमो नमः। मम नाम पद्मा। अहम जांजगीर मंडल अंतर्गते अकल्तरा विकास खंडे एकः ग्रामः अस्ति। रसेडा ग्रामे अहं निवसामि। अहम् एका शिक्षिका अस्मि। अहमपि सम्यक् रूपेण संस्कृतं वक्तुं न शक्नोमि। परन्तु अहं शनैः प्रयासं करिष्यामि यत् एकस्मिन् दिने अहमपि संस्कृतं वदिष्यामि। दिव्येश्वर शास्त्री महोदयः अहं प्रेरितवान् यत् कि अहं संस्कृतं किञ्चित् वदामि, तर्हि एकस्मिन् दिने अहमपि सम्यक्तया संस्कृतं वक्तुं संस्कृतभाषा अहं वक्तुं शक्नोमि। तर्हि अहम् उपस्थितवती। संस्कृतं सम्यक् रूपेण न वदामि, तर्हि अहं क्षमा प्रार्थी अस्मि। धन्यवादः। धन्यवादः। चिन्ता नास्ति, भवत्याः आत्मविश्वासः वर्तते, अत एव स्वकीयम् आत्मविश्वासं तथैव जागर्तु इति। तेनैव भवती वक्तुं शक्नोति। एवमेव अधुना यथा वाक्यानि उक्तवती अधुना भवती, तत्सर्वं प्रायः शुद्धमेव आसीत्, चिन्ता नास्ति। एवमेव कृत्वा वदिष्यन्ति चेत् अग्रेपि सम्यक् भविष्यति। आम्, चिन्ता नास्ति। धन्यवादाः। भवत्याः अत्र उपस्थितिः जाता, तदर्थं धन्यवादाः। भवती अत्र आगतवती, तदर्थं धन्यवादाः। आगत्य उक्तवती एकं वाक्यमपि, तदर्थं धन्यवादाः। इतोपि ये अवशिष्टाः सन्ति, ये वक्तुं कामयन्ते, ये शिक्षकाः इच्छन्ति वा, ते अत्र वक्तुं शक्नुवन्ति। धन्यवादः। प्रायः सर्वे उक्तवन्तः। धन्यवादाः। भवतीनां कृते समेषां कृते अयं संस्कृत महोत्सवस्य अयं प्रकल्पः आसीत्, शिक्षकाणां मुखे संस्कृत सम्भाषणं स्यात् इति। अहं वदामि, एकस्मिन् मण्डलान्तर्गते एव यथा अत्र वर्तन्ते संजय गुप्ता महोदयाः, अत्र सन्ति वा? संजय गुप्ता महोदयाः संयोजकाः भवन्ति। ते एव उक्तवन्तः, शिक्षकः इच्छन्ति, शिक्षकाः वाञ्छन्ति वयमपि तत्र प्रतियोगितायां भागं तत्र गृहीतुम् इच्छामः इति वा। तदर्थमेव इयं परिकल्पना जाता, शिक्षकाणां मध्येपि काचित् प्रतियोगिता भवेदिति। एतदर्थम् अत्र संजय गुप्ता महोदयाः सन्ति। अहं प्रार्थयामि भवन्तः अत्र वदन्तु इति। गुप्ता महोदयाः सन्ति? आम्, अत्र संजय गुप्ता महोदयाः ध्वनिः श्रूयते वा? आम्, भवन्तः रायगढ़ मण्डलस्य संयोजकाः सन्ति। आम्, वदन्तु। आं महोदय। आमाम्। आं महोदय, नमो नमः। आमां, वदन्तु। मम आं महोदय। वर्णानाम् अर्थसङ्घानां रसानां छन्दसामपि। वर्णानाम् अर्थसङ्घानां रसानां छन्दसामपि। मङ्गलानां च कर्तारौ
वन्दे वाणी विनायको। अत्र आभासीय सभा मध्ये उपस्थितः अध्यक्ष महोदयः, पटले उपस्थिताः विद्वांसः, सर्वेषां कृते अहं नमस्कारं करोमि, प्रणमामि। अस्मिन् अवसरे अहं निश्चितरूपेण किमपि वक्तुम् इच्छामि। सर्वेषां चिन्ता अस्ति अस्माकं सांस्कृतिक भाषा, ऐतिहासिक भाषा, ऐतिहासिक स्रोत, ज्ञान विज्ञानस्य स्रोत संस्कृत भाषा कथं तस्य प्रचार प्रसारः भवेत्, एषा चिन्ता सर्वेषां मनसि अस्ति। अहं संक्षिप्तरूपेण वदामि। संस्कृताय अहं कथं कर्तुं शक्नुमः, मम मनसि आगच्छति विचारद्वयं, विचारत्रयम्। आत्मने संस्कृतं प्रथम विचारः अस्ति, आत्मने संस्कृतं। द्वितीयः विचारः अस्ति परस्मै संस्कृतं। तृतीयः विचारः अस्ति जीवनं संस्कृतं। तर्हि अस्य अभिप्रायः किम् अस्ति? आत्मने संस्कृतं। वयं सर्वे स्वस्य कृते संस्कृतं किं कृतवन्तः? संस्कृतस्य अध्ययनं, संस्कृतस्य अवधारणा, संस्कृत संबंधित तथ्यानां ग्रन्थानाम् अध्ययनं वयं स्वस्य कृते कियत् कृतवन्तः? प्रथम संस्कृत व्याकरणस्य अध्ययनं, संस्कृत सम्भाषणस्य अध्ययनं स्वस्य कति विकासः इदानीं पर्यन्तम् अभवत्। द्वितीयः अस्ति वयम् अन्येषां कृते किं कृतवन्तः, तदपि चिन्तनीयमस्ति। यदि वयं स्वस्य कृते संस्कृतं सम्यक् कृतवन्तः, यदि वयम् अन्येभ्यः कृते संस्कृतं सम्यक् कृतवन्तः, तर्हि तृतीयस्य आवश्यकता अस्ति संस्कृतमय जीवनम्। अहं तु संस्कृतं पठितवान्, अहं संस्कृतं किञ्चित् जानामि। अन्येषां कृते अपि संस्कृतं, संस्कृतस्य से ते अपि कथं तेषां कृते अहं किं करणीयं करोमि, किन्तु तथापि संस्कृतस्य प्रभावः तादृशः न दृश्यते। तस्य कारणमस्ति वयं सर्वे संस्कृतमय जीवनं न कुर्मः इदानीं। यदि वयं सर्वे संस्कृताय समर्पितं भूत्वा संस्कृतमय जीवनं कुर्मः, तदा एव संस्कृतस्य उत्थानं भविष्यति। केवलम् अध्ययने अथवा केवलम् अध्यापने एव पर्याप्तं नासीत्। मम जीवनस्य घटना अहं वदामि। अहं मूलतः गणित विषयस्य विद्यार्थी आसम्। अहम् एकादश-द्वादश कक्षायां गणित विषयस्य विद्यार्थी आसम्। तदा मम एकः शिक्षकः एकवारम् उक्तवान्, संस्कृत भाषा, गणित विषयस्य शिक्षकः उक्तवान् एकवारं, सः वदति संस्कृत भाषायाः सम्बन्धः गणित विषये अपि अस्ति, विज्ञान विषये अपि अस्ति। अस्माकं देशस्य सर्वा वैज्ञानिक स्रोताः संस्कृतमेव अस्ति। तर्हि मम बाल मनसि तदा अहं नवम दशम कक्षायाम् आसम्। मम मनसि आसीत् जीवने एकवारं तु अवश्यमेव संस्कृतं पठामि। तर्हि किञ्चिदनन्तरं मम मनसि अन्य विचारः अपि आगतः। अहं चिन्तितवान् अस्मिन् जीवने तु संस्कृतं पठितुम् अहं समर्थः न अस्मि, किन्तु आगामी जन्मनि अवश्यमेव अहं संस्कृतं पठामि इति अहं चिन्तितवान्। अहं सत्यं वदामि, मम मनसि तदा भावना आगता। अस्मिन् जीवने तु यत्र कुत्र अहं पश्यामि संस्कृते श्लोकः लिखितः अस्ति, श्लोकस्य भावार्थं कर्तुं तदा अहम् असमर्थः आसम्। अहं चिन्तितवान् किं करणेन श्लोकस्य भावार्थः अहं जानामि, किं पठनेन संस्कृतस्य भावार्थम् अहं जानामि। यस्य श्लोकस्य प्रथमदर्शनं कृत्वा एव अहं प्रथमवारम् एव तस्य अर्थं ज्ञातुं शक्नोमि,
किं करणेन तथा संभवः भविष्यति। अस्मिन् जीवने तु तावत् अध्ययनं मम नास्ति, तदर्थम् अस्मिन् जीवने तथा कर्तुं तु न शक्नोमि। पूर्वस्मिन् जीवने यदि ईश्वरस्य कृपा भविष्यति तर्हि अहं पूर्वस्मिन् आगामी जन्मनि तु अवश्यमेव संस्कृतज्ञः भवामि, तथा अहं चिन्तितवान्। किन्तु ईश्वरस्य कृपया मम संस्कृत मित्राणि सन्ति, संयोगः अभवत्। इदानीम् अद्यैव अस्मिन्नेव कार्यक्रमे श्रीमान गणेश भगत महोदयः अस्ति, तेन सह मम मित्रता अभवत्। सः गुरुकुल पद्धत्या संस्कृत भाषा संस्कृतं पठितवान् अस्ति। सः अष्टाध्यायी पारंगतः अस्ति। तेन सह सानिध्यं प्राप्य स्वाध्यायं गृहे कृत्वा बारंबारम् अध्ययनं कृत्वा व्याकरण पुस्तकादिकं स्वाध्यायं कृत्वा इदानीं किंचित किंचित अहं चिन्तयामि अस्मिन्नेव जीवने अपि अहं संस्कृते किमपि कर्तुं पारयामि। एतद् ईश्वरस्य कृपा अस्ति। भवद्भ्यः विदुषां सर्वेषां शुभकामना अस्ति। भवत्सदृशानां विदुषाणां सान्निध्यस्य परिणामः अस्ति। इदानीं किंचित किंचित त्रुटिपूर्ण संस्कृत संभाषणं कर्तुम् अहम् इदानीम् आरम्भः कृतवान् अस्मि। किंचित कति मम संस्कृत मित्राणि अपि सन्ति, तैः सह इदानीं संस्कृतेन एव सम्भाषणं भवति, अभ्यासः अपि चलति। इदानीं पर्यन्तम् अहं संस्कृत सम्भाषण कक्षायाम् एकवारमपि न गतवान्, किन्तु श्रवणेन एव अध्ययनेन एव व्यवहारेण आनयित्वा एव किमपि लघु लघु अभ्यासं करोमि। इदानीं संस्कृत भाषया किंचित किंचित श्लोकादि लेखनमपि भवति। ईश्वरस्य कृपया भवत्सदृशानां विदुषैः सान्निध्येन। तर्हि यदि वयं वो चार्जर को दृढ़ देना तो निश्चयं कुर्मः चेत् फोन का अस्मिन् चार्जर दे जन्मनि देना तो। एव संस्कृत भाषा संबंधित वयं तां परिवर्धनं कर्तुं शक्नुमः। मम कथनस्य अभिप्रायः तथा एव अस्ति। अधिकम् इतोपि अधिकं न वदामि। सर्वेभ्यो नमो नमः इति उक्त्वा पुनः प्रणामं कृत्वा नमनं कृत्वा सर्वान् अहम् इदानीं स्व उद्बोधनं विरामं धन्यवादाः करोमि। गुप्ता धन्यवादाः। महोदयाः। धन्यवादाः महोदयाः, संजय गुप्ता महोदयाः। भवतां संस्कृतक्षेत्रे यदपि चिन्तितं तत् जातम्, अनुभूतम्। अत एव सम्यक्तया संस्कृतं पठितुम् इच्छन्ति स्म। यावान् यस्मिन् काले तस्मिन् काले एव अधुना भवन्तः अधीतवन्तः, ज्ञातवन्तः। अधुना सर्वान् तत्र अध्यापयन्ति, सम्यक्तया प्रेरयन्ति। तदर्थं भवन्तः धन्यवादार्हाः। भवन्तः सरलाः, सहजाः। भवन्तः उक्तवन्तः यथा शिक्षकाणामपि तथैव प्रतियोगिता स्यादिति कृत्वा अधुना संस्कृतसम्भाषणं भवतां विचारधारया अथ च शिक्षकाणां यथा स्थितिः आसीत् तत्सर्वं मनसि निधाय अधुना संस्कृतमहोत्सवे अयं कार्यक्रमः प्रकल्पितः। तदर्थं भवन्तः धन्यवादार्हाः। भवन्तः एवमेव अन्यान् अपि शिक्षकान् प्रेरयन्तु इति निवेदयामि। धन्यवादाः महोदयाः। अधुना अत्र विराजमानाः सन्ति। धन्यवाद महोदय। आम्, अत्र विराजमानाः सन्ति डॉक्टर पूर्णिमा केल्कर महोदयाः। अहं सकार्तज्ञं प्रणतिपुरस्सरं प्रार्थयामि अधुना शिक्षकान् सम्बोधयन्तु इति। अनन्तरं वयम् अध्यक्षीय उद्बोधनेन वयं कृतकृत्याः भविष्यामः। आम्। नवसभायै ध्वनिः श्रूयते न? आम्, श्रूयते। केयूराणि न भूषयन्ति पुरुषं चार्जर को दे देना तो। आराणचन्द्रोज्ज्वला न आईफोन का। स्नानं न विलेपनं न कुसुमं नालङ्कृता मूर्धजा वाण्येका समलङ्करोति पुरुषं या संस्कृता धार्यते क्षीयन्ते खलु भूषणानि सततं
वाग्भूषणं भूषणम्। सर्वान् प्रणमामि। मुखे संस्कृतं भवेत् इति संकल्प्य सर्वे संस्कृतानुरागिणः स्वचिन्तनम् एव उपस्थापयन्ति। वस्तुतस्तु संस्कृत भाषा एव गतिशीला वर्तते। एकं स्वाभाविकं सत्यमस्ति यत् संस्कृत विषयस्य ज्ञानं साहित्येन व्याकरणेन वा भवति, काव्याध्ययनेन मनसि स्वारस्यम् एव भवति, किन्तु भाषाज्ञानाय एव सम्भाषणम् आवश्यकम् अस्ति। किमर्थं? भाषायाः एव आधारभूमिः तु गतिशीलता वर्तते। कापि भाषा चाञ्चल्येन एव अग्रे सरति। यदि भाषायां सम्भाषणं न भवेत् तर्हि किं भवति? भाषायाः गतिः तु अवरुद्धा जाता। अनेन किं भवति? गत्यन्तरेण अथवा गतिं विना भाषायाः उपस्थापनं कथं? भाषायाः सक्रियत्वं कथं? सक्रियत्वम् अन्तरेण भाषायाः का गति, का स्थिति इति जानन्ति सर्वे। इति मत्वा, इति विचार्य अद्य संस्कृतमहोत्सवस्य अस्मिन् दिवसे शिक्षकाणां कृते संस्कृतसम्भाषण प्रतियोगितायाः आयोजनम् एव अभवत्। सर्वेषां कृते संस्कृतसम्भाषणम् अनिवार्यम्। वस्तुतस्तु अस्मिन् विषये तु शिक्षकाणां का स्थितिः? शिक्षकाणां कृते अस्य सम्भाषणस्य अनिवार्यत्वं किमर्थं, कथं वा? शिक्षकाः एव छात्राणां जीवनाधारः वर्तन्ते। जीवनस्य आधाराः वर्तन्ते शिक्षकाः। यदि शिक्षकाणां मुखे अथवा मनसि संस्कृतस्य स्थानं न, संस्कृतस्य सम्भाषणं न, तर्हि का गतिः भवति संस्कृतस्य इति न जाने। अस्तु, अस्मिन्नेव कार्यक्रमे सर्वे शिक्षकाः स्वं स्वं विचारम् एव प्रस्तुवन्ति। ते सर्वे विचाराः, ते शिक्षकाः अभिनन्दनीयाः। प्रथमं तावत् शास्त्री महोदयेन सत्यमेव उच्यते यत् भवति। तथा च गणेश महोदयः, भवान् अभिनन्दनीयः, अभिनन्दनीयो भवान्। संस्कृतस्य तु वैश्वीकरणम् एव भवति। संस्कृतभाषा वैश्वीकृता, विश्वे एव अस्याः सत्ता अस्ति। कस्मिन्नपि धर्मे, जात्यां वा संस्कृतस्य संकीर्णत्वं नास्ति इति गणेशमहोदयेन साक्षात् एव प्रतिबिम्बितः। वस्तुतस्तु अधुना गुप्ता महोदयेन
एव सत्यम् उच्यते यत् संस्कृतभाषायाः गणितविषयेन सह अन्तःसम्बन्धः अस्ति। कापि भाषा केनापि विषयेन सह सम्बद्धा इति स्वाभाविकता वर्तते, स्वभावसिद्धा वर्तते। अस्तु तावत् महोदयेन स्वस्य कृते, परस्य कृते, जीवनस्य कृते संस्कृतस्य अनिवार्यत्वं प्रतिपादितम् इति शोभनम् एव। यदि संस्कृतभाषायाम् एव सर्वे जनाः किञ्चित् किञ्चित् वदन्ति तर्हि भाषायां सत्ता सम्यक् रूपेण भवेत् इति अहं मन्ये। या शिक्षिका सा कथयति, श्रुति महोदया, वस्तुतस्तु संस्कृतभाषायाः एव सत्ता मुक्ता, बन्धनरहिता अस्ति। या विद्या सा विमुक्तये। यस्य सम्भाषणेन, यस्य विषयस्य अथवा यस्याः भाषायाः सम्भाषणेन जीवने मुक्तता, बन्धनराहित्यं भवति, सा भाषा, सा संस्कारयुक्ता भाषा संस्कृतभाषा इति अस्ति इति कथयन्ति सर्वे। अस्तु तावत् अस्मिन्नेव काले संस्कृते सम्भाषणं ये जनाः कुर्वन्ति तेषां हृदये आनन्दानुभूतिः एव भवति इति सत्यम्। संस्कृतं विना, संस्कृतसम्भाषणं विना, संस्कृतसम्भाषणस्य प्रयत्नं विना न किमपि सिद्धम्। प्रयत्नेन सर्वमेव सिद्धम्। अस्तु, समेषाम् एव महान् प्रयासः वर्तते। सर्वे शिक्षकाः अभिनन्दनीयाः एव वर्तन्ते। तथा च ये शिक्षकाः संस्कृतमाध्यमेन पाठयन्ति ते सर्वे अभिनन्दनीयाः। तथा च छात्रान् एव इति प्रोत्साहनं ये शिक्षकाः दास्यन्ति इति मम विश्वासः वर्तते। अस्तु तावत् महान् अभिनन्दनस्य अयं विषयः। अहं कथयामि, संस्कृतसम्भाषणम् एव समेषां कृते अनिवार्यं। तर्हि संकल्पनम् एव भवेत् यत् अहं संस्कृतं वदामि, संस्कृतं भारतं जयतु छत्तीसगढं। नमो नमः। नमस्कारः, धन्यवादाः केल्कर् महोदयाः। भवत्याः मार्गदर्शनं सदैव शिक्षकानां कृते भवति। अधुना भवती सम्यक्तया प्रेरितवती, तदर्थं भवती धन्यवादार्हाः। अधुना अस्याः सभायाः, अस्य कार्यक्रमस्य ये अध्यक्षं निर्वहन्ति तादृशाः आचार्याः प्रोफेसर् महेशचन्द्र शर्मा महोदयाः अत्र विराजन्ते। अहं प्रार्थयामि अधुना आलोडयन्तु, विचारयन्तु, बोधयन्तु इति आचार्याः। अखंड मंडलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। संस्कृत संभाषण कार्यक्रमे अथवा कस्मिन्नपि यस्मिन्नपि कार्यक्रमे अध्यक्षीय भाषणं संक्षिप्तं भवितव्यम् इति प्रसिद्धम्। मम कार्यमपि संक्षेपेण सूत्रेणैव भविष्यति।
सर्वैः शिक्षकैः सम्यक्तया सम्भाषितं मया श्रुतम् आनन्दम् अनुभवामि। विशेषरूपेण संजय गुप्त महोदयाः, गणेश राम भगत महोदयाः, दिव्येश्वर शास्त्री महोदयाः, अन्येपि सर्वैः, रामचरण साहू, सर्वैः सम्यक्तया प्रयासः कृतः। तत्र अशुद्धिः भवितुमर्हति, भवितुं शक्यते इति तु संयोजकेन एव स्वतन्त्रता दत्ता, सहयोगः कृतः, सम्यक्तया रचनात्मकं स्वमन्तव्यं प्रकटितम्। अनेनैव प्रकारेण संस्कृतस्य भाषणं संभाषणं भवति। सर्वे अपि संस्कृते वक्तुं पारयन्ति। तर्हि शोभनम्, आनन्दम् अनुभवामि। अधिकं वक्तव्यं नास्ति, यतोहि सारतया एव अध्यक्षीयं भवितव्यम्। अतः अहम् इत्थमेव वक्त्वा, भाषणं दत्वा, विचारं प्रकटं कृत्वा विरमामि। सर्वे भवन्तु सुखिनः इति मम। अहं बारंबारं संयोजकस्य प्रशस्तिं करोमि, यतोहि प्रयासः सम्यक् कृतः, शुभारब्धः, तस्य प्रगतिरपि भविष्यति। अमन्त्रमक्षरो नास्ति नास्त्य मूलम् अनौषधम्, अयोग्यो पुरुषो नास्ति योजकस्तत्र दुर्लभः, योजकः एव संयोजकः। धन्यवादः, नमो नमः। धन्यवादाः आचार्याः। भवतां मार्गदर्शनेन अथ च समेषाम् आशीर्वादेन वा समेषामत्र उपस्थितिः भवति, तदा वयम् एतादृशं कार्यक्रमम् अग्रे सारयितुं सफली भवामः। एतस्य संस्कृत महोत्सवस्य यः प्रयासः वर्तते, स च प्रयासः समेषां वर्तते। एकः कश्चन पुरुषः कर्तुं न शक्नोति। समेपि तत्तत् कोणेभ्यः विराजमानेभ्यः अस्माकं शिक्षकाः, अस्माकं संयोजकाः, अस्माकं संगठन सचिवाः, अस्माकं पदाधिकारिणः, अस्माकं अन्येपि आचार्याः सन्ति। ते समेपि आचार्याः एवं चिन्तयन्ति कथम् अस्य संयोजनस्य कार्यक्रमस्य सफली भूयादिति भवेद्वा इति। तदर्थं वयं विचिन्त्य एवं कुर्मः। अधुना वयं शान्तिमन्त्रेण अस्य कार्यक्रमस्य समापनं करिष्यामः। एतस्मात् पूर्वं श्वः अस्माकं कार्यक्रमः निर्धारितः वर्तते। नाट्यशास्त्रस्य विशेषता, विशेषरूपेण संस्कृत जगति नाट्यशास्त्रस्य कथं व्याख्यानम् अन्वाख्यानं प्रचलति तत्सर्वं प्रतिपादयिष्यन्ति प्रोफेसर मांडवी महोदया। पूर्वकुलपतिः वर्तते इंदिरा कला संगीत विश्वविद्यालयस्य। अहं तासां व्याख्यानं श्रोतुं कामाः श्रोष्यामश्च। अतएव भवतीनां पुनः निवेदनं वर्तते, आगत्य नाट्यशास्त्रे संस्कृत जगति कथं प्रयासः अधुना व्यावहारिक रूपेण जातः तत्सर्वं श्रोतुम् अत्र समुपस्थिताः भविष्यामश्च। अतएव निवेदनं पुनः 7 आगत्य श्रोष्यामः। 5मे दिवसे श्वः वयं तत्र गमिष्यामः। अधुना ये अत्र समागताः अस्माकं प्रार्थनाम् अधिकृत्य आचार्याः, तथैव प्रोफेसर महेश चंद्र शर्मा महोदयाः, डॉक्टर पूर्णिमा केलकर महोदयाः, अस्माकं संगठन सचिवाः, इतोपि अस्माकम् आचार्याः डॉक्टर रामबाबू मिश्रा महोदयाः, डॉक्टर उपेंद्र कुमार तिवारी महोदयाः, आयुष महोदयाः, वीरेंद्र महोदयाः,
श्रुति महोदयाः, रामचरण महोदयाः, ईश्वरी महोदयाः, मनोज महोदयाः, इतोपि निशा चंद्रा महोदयाः, दिव्येश्वर शास्त्री महोदयाः, अन्येपि ये श्रोतारः, गणेश राम महोदयाः, संजय गुप्ता महोदयाः, पद्मा महोदया, अन्येपि ये आचार्याः, श्रोतारः, संस्कृतानुरागिणः अत्र समागताः, ते सर्वे धन्यवादार्हाः सन्ति। यावान् कालः वयं संस्कृताय प्रयच्छामः तत्सर्वम् अस्माकं जीवनम्, अस्माकं कालमपि अमृतकालमिति वक्तुं शक्नुमः। अतएव सानन्देन सोत्साहेन संस्कृतमहोत्सवं वयं मन्यामहे इति प्रार्थना वर्तते अस्माकम्। आगच्छन्तु, वयं कल्याणमन्त्रेण विरामम् अत्र कृत्वा अग्रे पंचमे दिवसे प्रवेशं करिष्यामः। आगच्छन्तु, अनम्यूट कृत्वा सर्वे भवन्तु सुखिनः इति मन्त्रेण सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, सर्वे भवन्तु सुखिनः, सर्वे सन्तु भद्राणि पश्यन्तु, मा कश्चित् दुःखात् भवेत्। ओम शांति शांति शांति। सर्वेभ्यो प्रणामाः। शांति शांति। प्रणामाः। प्रणाम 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 प्रणाम।